निश्चयः बुद्धिवृत्तिः इत्युक्ते ज्ञानम्। तर्हि प्रतिविषयाद्यवसायो दृष्टम् इति एतद् प्रत्यक्षस्य लक्षणम्। अत्र दृष्टम् इति लक्ष्यं, प्रतिविषयाद्यवसायो इति लक्षणम्। अत्र प्रतिविषयाध्यवसायः इति कथनेन किं तात्पर्यम् इति अस्माभिः दृष्टं। गतदिवसे कक्षायाम् एतत् पठितम्। किमर्थं सर्वप्रथमं प्रत्यक्षस्य लक्षणं निरूपितं कारिकाकार्येण? यतोहि सर्वप्रमाणेषु प्रत्यक्षप्रमाणस्य ज्येष्ठत्वम् अस्ति। पुनश्च अन्यानि यानि अनुमानादिप्रमाणानि सन्ति तानि सर्वाणि अपि प्रत्यक्षाधीनानि सन्ति। अतः सर्वप्रमाणेषु ज्येष्ठत्वात् अनुमानादिप्रमाणानां च तदधीनत्वात् अपि च सर्वमतवादिनाम् अविप्रतिपत्तेः। इत्युक्ते सर्वाण्यपि दर्शनमतानि प्रत्यक्षस्य प्रामाण्यम् अवश्यम् अङ्गीकुर्वन्ति इति कारणतः कस्यापि विप्रतिपत्तिः अत्र नास्ति इति कारणतः कारिकाकारः सर्वादौ प्रत्यक्षलक्षणं निरूपितवान्। अत्र प्रतिविषयाध्यवसायः दृष्टम् इत्यत्र दृष्टम् इत्युक्ते प्रत्यक्षम्। अत्र दृष्टम् इति भागेन लक्ष्यस्य निर्देशः, प्रतिविषयाध्यवसायः इति लक्षणम्। प्रतिविषयम् इति शब्दस्य को अर्थः इति गतदिवसे चर्चा कृता। अर्थसन्निकृष्टम् इन्द्रियम् इति तात्पर्यम्। अध्यवसायः नाम ज्ञानम् इत्युक्ते बुद्धिव्यापारः, वृत्तिः। अहं पूर्वमपि बहुधा स्मारितवान् यत् सांख्ययोगदर्शने योगदर्शने वा समानतन्त्रमस्ति। सांख्ययोगदर्शने प्रमाणम् इति वृत्तिः, वृत्तिः प्रमाणम्। अतः एव योगदर्शन सूत्रकारेण श्रीमता महर्षिणा पतंजलिना वृत्तिनिरूपणावसरे यत्र पंचतयः वृत्तयः निरूपिताः तत्र प्रमाण विपर्यय विकल्प निद्रा स्मृतयः वृत्तयः इति कृत्वा सर्वादौ प्रमाण वृत्तिः उक्ता। अतः प्रमाणम् अपि वृत्तिः अस्ति, बुद्धिव्यापारः अस्ति इति ज्ञातव्यम्। एतदेव सांख्यतत्त्वकौमुदीकारेण अपि उक्तम्। अध्यवसायश्च बुद्धिव्यापारो ज्ञानम् इति उक्तम्। अध्यवसायः नाम ज्ञानम्, बुद्धिव्यापारः इति तात्पर्यम्। अस्माभिः प्रक्रिया ज्ञाता आसीत् यत् इन्द्रियद्वारेण बुद्धिः अंतःकरणं विषयं प्रति गच्छति, बुद्धिवृत्तिः विषयं प्रति गच्छति। इदानीं प्रश्नः भवति, बुद्धिः तु अचेतना अस्ति, तर्हि अचेतना बुद्धिः कथं क्रियां करोति इति। अत्र समाधानम् अग्रे अपि कारिकायां भवन्तः पठिष्यन्ति। अहं गतदिवसे संक्षेपेण उक्तवान् अपि अस्मि। तस्मात् तत्संयोगात् अचेतनं चेतनवदिव लिंगम्। वस्तुतः पुरुषस्य सानिध्य कारणतः, पुरुषस्य संबंध कारणतः अचेतना अपि बुद्धिः चेतनवत् भवति। सा चेतनां प्राप्य बुद्धिवृत्तिः इन्द्रियद्वारेण पदार्थं प्रति गच्छति। इन्द्रियद्वारेण इत्युक्ते इन्द्रियं द्वारम् अस्ति। सांख्यदर्शने यथा न्यायदर्शने इन्द्रियं प्रमाणम् इति स्वीकृतं प्रमाकरणत्वात्, तथा अत्र इन्द्रियं प्रमाणम् इति न स्वीकृतं। वृत्तिः प्रमाणम्, बुद्धिवृत्तिः प्रमाणम् अस्ति। अतः इन्द्रियं किमस्ति? द्वारम् अस्ति। अतः एव योगदर्शने सूत्रकारेण
यदा प्रमाणवृत्तिः निरूपिता तदवसरे योगसूत्रस्य भाष्यकारेण श्रीमता व्यासदेवेन प्रत्यक्षलक्षणम् इत्थं निरूपितम्। इन्द्रियप्रणालिकया, इन्द्रियप्रणालिकया इति उक्तम्। अहं पूर्वदिवसे अपि उक्तवान्, प्रणाली प्रणालिका इति भवति। इत्युक्ते यथा अस्माकं गृहेषु जलवितरणप्रणाली अस्ति, नलिका भवति, नलिकाद्वारेण जलम् आगच्छति, नलिका कुत्रापि न गच्छति, जलमेव ततः आगच्छति। अतः तद्वदेव इन्द्रियाणि न गच्छन्ति, इन्द्रियाणां द्वारेण, इन्द्रियद्वारेण, इन्द्रियप्रणालिकया चित्तस्य वृत्तिः गच्छति। तर्हि प्रत्यक्ष प्रक्रिया का, प्रत्यक्षस्य स्वरूपं किम् इति जिज्ञासायां व्यासभाष्यस्य एषा पंक्तिः महत्वपूर्णा अस्ति। अत एव मया अत्र भवतां पुरतः उपस्थापिता। इन्द्रियप्रणालिकया चित्तस्य बाह्यवस्तूपरागात्, बाह्यवस्तुना सह यदा चित्तस्य सम्बन्धः भवति तर्हि उपरागः सम्बन्धः, बाह्यवस्तूपरागात् तद्विषया, तद्वस्तु विषया, तच्च वस्तु सः पदार्थः येन सह चित्तस्य सम्बन्धः इदानीं भवति। इत्युक्ते चित्तवृत्तिः तदाकारा पदार्थाकारा कारिता जाता, सः पदार्थः कीदृशः अस्ति? सः सामान्य विशेषात्मा अस्ति। पदार्थः सामान्य विशेषात्मा भवति। गतदिवसे एषा चर्चा कृता। प्रत्येकमपि पदार्थः सामान्य विशेषात्मा भवति। यथा घटः, सर्वेष्वपि घटेषु घटत्व सामान्यम् अपि भवति, किन्तु तस्मिन् तस्मिन् व्यक्तौ घटे कश्चन विशेषः अपि भवति। यथा एतद् दूरभाषयन्त्रम्, भवतां हस्ते अपि दूरभाषायन्त्रम् अस्ति, अन्येषां हस्ते अपि एतादृशं यन्त्रं स्यात्। तर्हि अत्र दूरभाषयन्त्रत्वम् इति सामान्यं सर्वत्र अस्ति। मम यन्त्रमपि दूरवाणी इति उच्यते। भवतः हस्ते यद् यन्त्रम् अस्ति तस्य कृतेपि दूरवाणी इति प्रयोगः क्रियते। एतत् सामान्यमस्ति, किन्तु तत्र विशेषाः भवितुम् अर्हन्ति। यदा एतद् MI कम्पनी इत्यस्य अस्ति, अथवा एतद् सैम्संग् इत्यस्य अस्ति, अथवा एतस्य एतावत् सामर्थ्यम् अस्ति, एतद् मदीयम् अस्ति, अत्र स्वस्वामिभावसम्बन्धः पृथक् पृथक् भवितुम् अर्हति। एवं प्रत्येकमपि वस्तु, प्रत्येकमपि पदार्थः सामान्यविशेषात्मा भवति। तस्य सामान्यविशेषात्मनः पदार्थस्य विशेषस्य निश्चयं प्राधान्येन या वृत्तिः करोति, विशेषावधारण प्रधाना वृत्तिः प्रत्यक्षं प्रमाणम्। वृत्तिः प्रत्यक्षं प्रमाणम् इति एषः अंशः अवश्यं स्मरणीयः। यद् वृत्तिः प्रमाणम् अस्ति, भवतु नाम अनुमानं स्यात्, प्रत्यक्षं स्यात्। अनुमानं यदा बोध्यते तदानीम् उच्यते सामान्य अंशस्य अवधारण प्रधाना वृत्तिः अनुमानमिति, अग्रे वयं पठामः। किन्तु प्रत्यक्षे विशेषस्य अवधारणं क्रियते। अत एव उक्तं विशेषावधारण प्रधाना वृत्तिः प्रत्यक्षं प्रमाणम् इति। अस्य प्रमाणस्य फलं किम्? फलम् अविशिष्टः पौरुषेयश्चित्तवृत्तिबोधः। एतदपि योगसूत्र व्यासभाष्यस्य वचनमस्ति। यद् प्रमाणम् इत्युक्ते प्रमायाः करणम्। यत् किमपि करणं भवति तत् फलवत् भवति। अतः करणस्य फलम् अवश्यं वक्तव्यम्। प्रत्यक्षमपि प्रमाणमस्ति, तर्हि तस्य फलं किम्? प्रमाणस्य फलं प्रमा एव भवति। यतोहि प्रमाणं प्रमायाः एव करणम् अस्ति। अतः प्रमाणस्य फलं प्रमा एव। तर्हि
सांख्ययोगदर्शने प्रमायाः स्वरूपं किम्? अत एव तत्र व्यासदेवेन उक्तं फलम् अविशिष्टः इत्युक्ते प्रमाणाद् प्रमाणं किं वृत्तिः तस्याः बुद्धिवृत्तेः प्रमाणरूपायाः बुद्धिवृत्तेः अविशिष्टः किमपि विशेषः नास्ति सा एव बुद्धिवृत्तिः यदा पुरुषे प्रतिबिंबिता भवति अथवा तस्याः बुद्धिवृत्तेः पुरुषः यदा अभिमानं करोति अहं जानामि इति तदानीं सः चित्तवृत्तिबोधः पौरुषेयः एषः पौरुषेयश्चित्तवृत्तिबोधः एव प्रमा इति उच्यते तदा वृत्तिरूप एव अस्ति चित्तवृत्तेः बोधः चित्तवृत्तिबोधः वृत्तिः प्रमाणं यत् प्रमाणमस्ति कुत्र बुद्धिवृत्तिरूपेण सा एव बुद्धिवृत्तिः यदा पुरुषगता भवति तदानीं प्रमा इति उच्यते अत्र पौरुषेयबोधः यः अस्ति तत्र यतोहि वस्तुतः किं भवति प्रथम अवस्थायां बुद्धिनिष्ठं ज्ञानं भवति तत् प्रमाणम् इति उच्यते द्वितीय स्थिति भवति यदा तद् ज्ञानं पुरुषनिष्ठं भवति तदानीं प्रमा उच्यते यद्यपि बुद्धिवृत्तिः यदा बुद्धिनिष्ठा अस्ति चित्तवृत्तिः यदा बुद्धिनिष्ठा अस्ति यदा च पुरुषनिष्ठा अस्ति उभयत्रापि भेदः नास्ति किमर्थं यथा बिम्बः तथा प्रतिबिम्बः बिम्ब प्रतिबिम्बयोः मध्ये कश्चन भेदः न भवति इति कारणतः वस्तुतः कश्चन भेदः नास्ति अत एव फलम् अविशिष्टः इति उक्तम् एतदेव विज्ञानभिक्षोः प्रसिद्धं वचनमस्ति भवन्तः वारं वारं श्रोष्यन्ति एकमेव दर्शनम् ख्यातिरेव दर्शनम् एकमेव दर्शनम् एकमेव दर्शनमस्ति उभयत्रापि पुरुषनिष्ठं यद् दर्शनमस्ति ज्ञानमस्ति तदपि तथैव अस्ति यथा तद्बुद्धिनिष्ठम् आसीत् उभयत्र भेदः नास्ति फलम् अविशिष्टः योगसूत्रे वृत्तिसारूप्यमितरत्र इति सूत्रेपि एषः अंशः चर्चितः अस्ति अहं गतदिवसे उक्तवान् आसम् अत्र एकप्रतिबिम्बवादः सिंगल रिफ्लेक्शन थ्योरी द्विप्रतिबिम्बवादः इति सिद्धान्तद्वयमस्ति यतोहि पुरुषः बुद्धेः प्रतिसंवेदी इति उक्तम् तर्हि अत्र सिद्धान्तद्वयं किम् अस्ति एकं तु सिंगल रिफ्लेक्शन थ्योरी एकप्रतिबिम्बवादः द्वितीयः डबल रिफ्लेक्शन थ्योरी द्विप्रतिबिम्बवादः एकप्रतिबिम्बवादः वाचस्पति मिश्रस्य सिद्धान्तः अस्ति द्विप्रतिबिम्बवादः विज्ञानभिक्षोः सिद्धान्तः अस्ति वाचस्पति मिश्रस्य मतं किमस्ति मया तत्त्ववैशारदी इति वाचस्पति मिश्रस्य प्रसिद्धा टीका अस्ति योगदर्शने तस्याः एकं वचनम् अत्र लिखितमस्ति न हि पुरुषगतो बोधो जन्यते अपितु चैतन्यमेव बुद्धिदर्पण प्रतिबिंबितं बुद्धिवृत्त्या अर्थाकारया तदाकारताम् आपद्यमानं फलम् इत्युक्ते पुरुषे कश्चन विशिष्टः बोधः न जन्यते अपितु चैतन्यमेव बुद्धिदर्पण प्रतिबिंबितम् पश्यन्तु अहम् उक्तवान् यत् बुद्धिः कथं क्रियां करिष्यति अचेतना बुद्धिः अस्ति अतः पूर्वं चितिछाया प्रथमा चितिछायापत्तिः स्वीकृता चिति इत्युक्ते चेतना पुरुषः तर्हि पुरुषस्य प्रतिबिम्बः बुद्धौ भवति तेन अचेतनापि बुद्धिः चेतनवत् भवति सा चेतनां प्राप्य बुद्धिवृत्तिः इन्द्रियद्वारेण पदार्थं प्राप्य पदार्थेन सह
संबंधं प्राप्य तदाकाराकारिता भवति। एषा तदाकाराकारिता चित्तवृत्तिः प्रमाणम् अस्ति इति अस्माभिः पठितम्। एषा एव तदाकाराकारिता युक्तं खलु अर्थाकारया बुद्धिवृत्त्या। एषा अर्थाकाराकारिता या बुद्धिवृत्ति अस्ति। यः प्रतिबिंबितः पुरुषः पूर्वमेव प्रथमचिति छायापत्तिरूपेण प्रतिबिंबितः पुरुषः तत्र बुद्धौ अस्ति। स एव प्रतिबिंबितः पुरुषः एव तस्याः अभिमानं करोति। तदानीं तत्फलं प्रमा इति उच्यते। अतः एकप्रतिबिम्बवादः किमर्थं? प्रथमा चितिछायापत्तिरूपः एकः एव अत्र प्रतिबिम्बः स्वीकृतः इति कारणतः एकप्रतिबिम्बवादः इति उच्यते, सिंगल रिफ्लेक्शन थ्योरी। किन्तु अत्र मतभेदः अस्ति विज्ञानभिक्षोः। सः वाचस्पतिमिश्रस्य एतन्मतं नाङ्गीकरोति। तस्य कथनम् अस्ति यथा च चिति बुद्धेः प्रतिबिम्बम् एवं बुद्धौ अपि चित् प्रतिबिम्बं स्वीकार्यम्। इत्युक्ते तस्य मते प्रथमतः यथा वाचस्पतिमिश्रस्य मिश्रेण यथा प्रक्रिया उक्ता अस्ति तथैव तेनापि अङ्गीक्रियते। इत्युक्ते अचेतनायां बुद्धौ चेतनस्य पुरुषस्य प्रतिबिम्बः भवति। तत् सान्निध्यवशात् अचेतनापि बुद्धिः चेतनवत् भवति। इन्द्रियद्वारेण पदार्थम् अभिसंबन्ध्य पदार्थं प्राप्य तदाकाराकारिता भवति इति एतावत् प्रक्रिया उभयत्र समाना। किन्तु वाचस्पतिमिश्रमते किं? तस्याः तदाकाराकारितायाः बुद्धिवृत्तेः अभिमानं सः प्रतिबिम्बतः पुरुषः एव करोति। अतः डबल रिफ्लेक्शन इति न अपेक्षितम्। द्वितीय प्रतिबिम्बः तेन न अङ्गीकृतः। किन्तु विज्ञानभिक्षु मते किमस्ति? बुद्धिवृत्तिः प्रमाणमिति तावत् समाना एव प्रक्रिया। तदनन्तरं सा तदाकाराकारिता चित्तवृत्तिः बुद्धिः चेतने सन्निहिते चेतने पुरुषे प्रतिबिंबिता भवति। इत्युक्ते प्रथमं पुरुषस्य बुद्धौ प्रतिबिंबः, अनन्तरं तदाकाराकारितायाः बुद्धेः पुरुषे प्रतिबिंबः। एवं प्रतिबिंबद्वयम् अत्र स्वीकृतम्। पुरुषप्रतिबिंबः बुद्धिप्रतिबिंबश्च। अतः एषः डबल रिफ्लेक्शन थ्योरी द्विप्रतिबिंबवादः इति स्वीक्रियते। एतत् मतद्वयम् अत्र स्थापितम् अस्ति। अस्तु, इदानीम् एतावत् स्मर्तव्यं वाचस्पतिमिश्रस्य एकप्रतिबिंबवादः अस्ति, विज्ञानभिक्षोः द्विप्रतिबिंबवादः अस्ति। यदा भवन्तः यदि आचार्यकक्षायां दर्शनं पठन्ति तर्हि तत्र एतेषां विस्तरेण ज्ञानं भविष्यति। इदानीं संक्षेपतः एतावत् निरूपणम् अपेक्षितम् आसीत्। इदानीं वयं कारिकायाः द्वितीय अंशं किञ्चित् चर्चयितुम् इच्छामः। प्रतिविषयाद्यवसायो दृष्टं तल्लिङ्गलिङ्गिपूर्वकं त्रिविधम् अनुमानमाख्यातम् इति यत् उक्तं। यत् त्रिविधम् अनुमानम् आख्यातं तल्लिङ्गलिङ्गिपूर्वकम् इति उक्तम्। अत्र तत् शब्देन तद् अनुमानम् इति गृह्यते। तर्हि अनुमानम् इति लक्ष्यं। तस्य लक्षणं किं? लिङ्गलिङ्गिपूर्वकम्। तर्हि लिङ्गं किं भवति, लिङ्गी किं भवति, एतद्द्वयम् अस्माभिः ज्ञातव्यं। यत् लिङ्गलिङ्गिपूर्वकं भवति तत् अनुमानं भवति। तच्च अनुमानं त्रिविधम् अस्ति इति अग्रे वयं पठामः। इदानीं लक्षणं पश्यन्तु। लिङ्गलिङ्गिपूर्वकं। लिङ्गं नाम व्याप्यं, लिङ्गी नाम व्यापकम्। इदानीं व्याप्यं किम् अस्ति, व्यापकं किम् अस्ति इति अग्रे वयं चर्चयामः। अधिकदेशवृत्तित्वं व्यापकत्वम् इति स्मर्तव्यम्। अल्पदेशवृत्तित्वं व्याप्यत्वम् इति स्मरणीयम्। यथा भवन्तः तर्कभाषायां पठितवन्तः स्युः यत्
पर्वतो वह्निमान् धूमवत्वात् इत्यत्र धूमवत्व हेतुना पर्वते अग्निः अनुमीयते। अत्र धूमः व्याप्यमस्ति, अग्निः व्यापकमस्ति। एषः व्याप्य व्यापकभावः एव व्याप्तिः। वस्तुतः व्याप्तिबलेन एव एतद् व्याप्यम् एतच्च व्यापकम् इति वक्तुं शक्यते। ययोः परस्परं व्याप्तिः भवति तयोः एव परस्परं व्याप्य व्यापकभावः अपि भवति। यतोहि यत्र यत्र धूमः भवति तत्र तत्र अवश्यम् अग्निः भवति इति नियत साहचर्य संबंधः अस्ति। एतेन ज्ञायते, किन्तु एवं नास्ति यत्र यत्र अग्निः भवति तत्र तत्र धूमः अपि भविष्यति। यथा अस्माकं गृहे एतत् लिक्विड पेट्रोलियम गैस भवति खलु, एलपीजी, तत्र धूमः न भवति। भवति किं धूमः? न भवति, किन्तु अग्निः अस्ति। एवमेव बहुत्र अग्निः दृश्यते किन्तु धूमः न दृश्यते। किन्तु तथा कदापि न भवति यत् धूमः अस्ति अग्निः नास्ति इति। यत्र यत्र धूमः भवति तत्र अग्निः अवश्यं भवति। इत्युक्ते किं? यत्र धूमः अस्ति तत्र अग्निः अवश्यमस्ति, किन्तु यत्र अग्निः अस्ति तत्र धूमः अवश्यमस्ति इति वक्तुं न शक्यते। एतेन ज्ञायते यद् अग्निः अधिकदेशवृत्तिमान् अस्ति, तस्य व्यापकत्वं स्वीक्रियते। पुनः लिंगस्य हेतोः व्याप्यत्वम् अंगीक्रियते। इदानीम् अग्रे पुनः व्याप्यव्यापकभावं वदामि। अत्र व्याप्यं किं? धूमादिर्व्याप्यो वह्न्यादिर्व्यापकः। पश्यन्तु, लक्षणे लिंगलिंगिपूर्वकं। यत् लिंगलिंगिपूर्वकं नाम व्याप्य व्यापक भाव पूर्वकं, किन्तु लिंग इति शब्देन, लिंगी इति शब्देन लिंगम अस्य अस्ति इति। लिंगम नाम किं? लिंगम इत्युक्ते किं? व्याप्यं धूमः। तर्कभाषां के पठितवन्तः सन्ति अत्र भवत्सु? ज्ञानसिन्धु, लिंग इति शब्दस्य अर्थं वक्तुं शक्नोति वा? तर्कभाषामतेन किमस्ति? व्याप्ति बलेनार्थ गमकं लिंगम इति। व्याप्ति बलेन यह अर्थ बोध्यते अथवा ज्ञायते तल्लिंगम अस्ति। अस्तु, साधु। व्याप्ति बलेन अर्थगमकं। व्याप्ति इत्युक्ते नियतसाहचर्य संबंधः। तस्य धूमस्य अग्निना सह यो नियतसाहचर्य संबंधः अस्ति, यः नियतसाहचर्य संबंधः अस्ति, या व्याप्ति अस्ति, तस्याः व्याप्त्याः बलेन, व्याप्ति बलेन अर्थम अग्निं गमयति, बोधयति इति कारणतः धूमः अग्नेः लिंगम् इति उच्यते। अत्र यदा पर्वतो वह्निमान् धूमवत्वात् इति उच्यते, तदा धूमः अग्नेः लिंगम् इति। तर्हि लिंगं यत्र भवति तत्र लिंगी अवश्यं भवति इति व्याप्ति संबंधः अस्ति द्वयोः। व्याप्य व्यापक भावः अस्ति। मया पूर्वमेव उक्तं, लिंगं व्याप्यं, लिंगी व्यापकं। व्याप्य व्यापक भावः एव व्याप्ति अस्ति। तर्हि यत्र लिंगम् अस्ति तत्र लिंगी अवश्यं स्यात्। एतेन किं? पक्षधर्मता अपि सूचिता। पक्षः इत्युक्ते पर्वतः। संदिग्ध साध्यवान् पक्षः इति भवन्तः जानन्ति, तर्कभाषायां पठितवन्तः सन्ति। यत्र साध्यस्य अग्नेः विषये संदेहः अस्ति, यद् अत्र पर्वते अग्निः अस्ति अथवा नास्ति इति संदेहः अस्ति। अतः तस्मिन् पक्षे पर्वते साध्यस्य या स्थितिः अस्ति तदर्थं पक्षधर्मता, एतत् पक्षधर्मता ज्ञानम् अपि आवश्यकं भवति। वस्तुतः अनुमानस्य अंगद्वयम् अस्ति, व्याप्तिः पक्षधर्मता च। अतः एव एतेन तत् लिंग लिंगी पूर्वकम् इति कारिका अंशेन, कारिका भागेन किम् अधिगतम् अस्माभिः? तत् व्याप्य व्यापक भाव पक्षधर्मता ज्ञान पूर्वकम् अनुमानम्। अनुमानम् इत्युक्ते किम्?
यद व्याप्य व्यापक भाव पक्ष धर्मता ज्ञान पूर्वकम तत् अनुमानम इति अनुमान सामान्य लक्षणम भवति। प्रत्येकम अनुमान भेदे एतद् लक्षणम अवश्यम घटते। मया उक्तं खलु व्यापकम एतत् चित्रेण पश्यन्तु अवगतं भवेत्। अधिकदेशवृत्तित्वं भवति, व्याप्यम् अल्पदेशवृत्तित्वम् इति भवति। अत्र दृष्टवन्तः खलु यत् एतद् अल्पदेशवृत्तित्वं यद् व्याप्यस्य यत् स्थानमस्ति तत् सर्वमपि व्यापकेन पूरितम् अस्ति। वस्तुतः एतत् सर्वमपि अत्र चिन्तयन्तु अग्निः, तर्हि अग्निः अत्र सर्वत्र अस्ति, किन्तु धूमः केवलम् अत्रैव अस्ति यत्र पीतवर्णीयम् एतद् दृश्यते, अल्पदेशवृत्तित्वं। तर्हि यत्र यत्र धूमः अस्ति तत्र तत्र अग्निः अवश्यम् अस्ति एव, किन्तु कश्चन भागः तादृशः अपि अस्ति यत्र धूमः नास्ति किन्तु अग्निः अवश्यम् अस्ति। अतः अग्निः व्यापकः, धूमो व्याप्यः। एवं अनयोः परस्परं व्याप्य व्यापक भावः अस्ति। अनुमानस्य एतद् अंगद्वयं व्याप्तिः इत्युक्ते नियत साहचर्य संबंधः, पक्षधर्मता च। तद् लिंगं पक्षे अस्ति अथवा नास्ति, यस्य व्यापकेन समं व्याप्तिभावः गृहीतः अस्ति। एतच्च अनुमानं त्रिविधम् इति कारिकाकारः प्रतिपादयति। मया सांख्यतत्त्व कौमुदीक्रमेण अत्र भागद्वयं कृत्वा अनन्तरं तस्य भागत्रयं दर्शितमस्ति। तत् त्रिविधम् अनुमानम् आख्यातम् इति कारिकायां पङ्क्तिः अस्ति। तत् त्रिविधं किम्? एकं पूर्ववत्, शेषवत्, सामान्यतो दृष्टम्, एतत् त्रिविधम् इत्येव अस्ति। किन्तु एतद् अनुमानं वीतम् अवीतम् इति भेदेन आदौ द्विधा विभक्तं टीकाकारेण। वीतं द्विधा अस्ति, पूर्ववत् सामान्यतो दृष्टम् इति भेदद्वयम् वीतानुमानस्य। अवीतानुमानं यदस्ति तदेव शेषवत् इति अनुमानम् अस्ति। अन्वयमुखेन प्रवर्तमानं यत् अनुमानम् अस्ति तद् वीतम् अस्ति, निषेधमुखेन प्रवर्तमानं तत् अवीतम् अस्ति, निषेधकं शेषवत् इति अस्ति। एतस्य अनुमानस्य भेदत्रयस्य श्वः विस्तरेण वयं सोदाहरणं निरूपणं करिष्यामः। अद्य एतावदेव। स्पष्टमस्ति वा? ज्ञानसिन्धो अथवा अन्ये वदन्तु। जितेन्द्रः, राजेश कुमारः। स्पष्टं महोदय। अस्तु, धन्यवादाः सर्वेभ्यः। भवन्तः अपि धन्यवादः महोदय।